अथ चतुष्षष्ठितमः सर्गः। सुग्रीवेणैव मुक्तस्तु हृष्टो दधिमुखः कपिः राघवं लक्ष्मणं चैव सुग्रीवं चाभ्यपादयत्। सप्रणम्यथ सुग्रीवं राघवौ च महाबलौ वानरैः सहितः शूरैर्दिवमेवोत्पपातः। स यथैवागतः पूर्वं तथैव त्वरितं गतः निपत्य गगनाद् भूमौ तद्वनं प्रविवेशः। स प्रविष्टो मधुवनं ददर्श हरियूथपान् विमदानुद्धतान् सर्वान् मेहमानान् मधुदकम्। सतानुपागमद्वीरो बद्ध्वा करपुटाञ्जलिम् उवाच वचनं लक्ष्मण मिदं हृष्टपदङ्गदम्। सौम्यरोषो न कर्तव्यो यदेभिः परिवारणम् अज्ञानाद्रक्षिभिः क्रोधाद् भवन्तः प्रतिषेधिताः। श्रान्तो दूरादनुप्राप्तो भक्षयस्व स्वकं मधु युवराजस्त्वमीशश्च वनस्यास्य महाबल। मौर्ख्यात् पूर्वं कृतो रोषस्तद्भवान् क्षन्तुमर्हति यथैवं हि पिता ते भूत् पूर्वं हरिगणेश्वरः। तथा त्वमपि सुग्रीवो नान्यस्तु हरिसत्तम आख्यातं हि मया गत्वा पितृभ्यश्च तवानघ। इहोपयानं सर्वेषामेतेषां वनचारिणां भवदागमनं श्रुत्वा सहैभिर्वनचारिभिः। प्रहृष्टो न तु रुष्टोऽसौ वनं श्रुत्वा प्रदर्शितं प्रहृष्टो मां पितृभ्यस्ते सुग्रीवो वानरेश्वरः। शीघ्रं प्रेषय सर्वांस्ता नितिहोवाच पार्थिवः। श्रुत्वा दधिमुखस्यैतद्वचनं श्लक्ष्णमङ्गदः अब्रवीत्तान् हरिश्रेष्ठो वाक्यं वाक्यविशारदः। शङ्के श्रुतोऽयं वृत्तान्तो रामेण हरियूथपः। अयं च हर्षादाख्याति तेन जानामि हेतुना तत्क्षमं नेह न स्थातुं कृते कार्ये परन्तपः। पीत्वा मधु यथा कामं विक्रान्ता वनचारिणः किं शेषं गमनं तत्र सुग्रीवो यत्र वानरः। सर्वे यथा मां वक्ष्यन्ति समेत्य हरिपुङ्गवाः तथास्मि कर्ता कर्तव्ये भवद्भिः परवानहम्। नाज्ञापयतु मीशोऽहं युवराजोऽस्मि यद्यपि अयुक्तं कृतकर्माणो यूयं दर्शयितुं बलात्। ब्रुवतश्चाङ्गदस्यैव श्रुत्वा वचनमुत्तमं प्रहृष्टमनशो वाक्य मिदमूचुर्वनौकसः। एवं वक्ष्यति को राजन् प्रभूसन् वानरर्षभ ऐश्वर्यमदमत्तो हि सर्वोऽहमिति मन्यते। तव चेदं सुसदृशं वाक्यं नान्यस्य कस्यचित् सन्नतिर्हि तवाख्यादि भविष्युच्छुभयोग्यता। सर्वे वयमपि प्राप्तास्तत्र गन्तुं कृतक्षणाः। स यत्र हरिवीराणां सुग्रीवः पतिरव्ययः। त्वया ह्यनुक्तैर्हरिभिर् नैव भक्षक्यं पदात्पदं क्वचिद्गन्तुं हरिश्रेष्ठ
ब्रूम सत्यमिदं तु ते। एवं तु वदतां तेषा मङ्गदः प्रत्यभाषत साधु गच्छाम इत्युक्त्वा खमुत्पेतुर्महाबलाः। उत्पतन्तमनूत्पेतुः सर्वे ते हरियूथपाः कृत्वाकाशं निराकाशं यन्त्रोत्क्षिप्ता इवोपलाः। अङ्गदं पुरत कृत्वा हनूमन्तं च वानरं तेऽम्बरं सहसोत्पत्य वेगवन्तः प्लवङ्गमाः। विनदन्तो महानादं घनाभातेरिता यथा अङ्गदे समनुप्राप्ते सुग्रीवो वानरेश्वरः। उवाच शोकसन्तप्तं रामं कमललोचनं समाश्वसि हि भद्रं ते दृष्टा देवी न संशयः। नागन्तुमिह शक्यन्तै रतीतसमयैरिह अङ्गदस्य प्रहर्षाच्च जानामि शुभदर्शन। न मत्सकाशमागच्छेत् कृत्ये हि विनिपातिते युवराजो महाबाहुः प्लवतामङ्गदो वरः। यद्यप्यकृतकृत्यानामीदृशः स्यादुपक्रमः भवेत्तु दीनवदनो भ्रान्त विप्लुतमानसः। पितृपैतामहं चैतत् पूर्वकैरभिरक्षितं न मे मधुवनं हन्याद् दृष्ट्वा मदृष्ट्वा जनकात्मजम्। पितृपैतामहं चैतत् पूर्वकैरभिरक्षितं न मे मधुवनं हन्याद् अदृष्ट्वा जनकात्मजम्। कौशल्यासु प्रजा राम समाश्वशिः सुब्रत दृष्टा देवी न सन्देहो न चान्येन हनूमत। नह्यस्य कर्मणो हेतुः साधने तद्विधो भवेत् हनूमतीह सिद्धिश्च मतिश्च मतिसत्तम। व्यवसायञ्च शौर्यञ्च श्रुतञ्चापि प्रतिष्ठितम् जाम्बवान्यत्र नेता स्याद् अङ्गदश्च हरीश्वरः। हनूमांश्चाप्यधिष्ठाता न तत्र गतिरन्यथा मा भूश्चिन्ता समायुक्तः सम्प्रत्यमितविक्रम। यदा हि दर्पितोदग्राः सङ्गताः काननौकसः नैषामकृतकार्याणामीदृशस्यादुपक्रमः। वनभङ्गेन जानामि मधूनां भक्षणेन च ततः किल किला शब्दं शुश्रावासन्नमम्बरे। हनूमत्कर्मदृप्तानां नदतां काननौगजां किष्किन्धामुपयातानां सिद्धिं कथयतामिव। ततश्रुत्वा निनादं तं कपीनां कपिसत्तमः आयताञ्चितलाङ्गूलः सोऽभवद्धृष्टमानसः। आजग्मुस्तेऽपि हरयो रामदर्शनकाङ्क्षिणः अङ्गदं पुरत कृत्वा हनूमन्तं च वानरम्। तेऽङ्गदप्रमुखा वीराः प्रहृष्टाश्च मदान्विताः निपेतुर्हरिराजस्य समीपे राघवस्य च। हनूमांश्च महाबाहुः प्रणम्य शिरसा ततः नियतामक्षतां देवीं राघवायन्यवेदयत्। दृष्टा देवीति हनुमद् वदनादमृतोपमम् आकर्ण्यवचनं रामो हर्षमापसलक्ष्मणः।
निश्चितार्थं ततस्तस्मिन् सुग्रीवं पवनात्मजे लक्ष्मणः प्रीतिमान् प्रीतो बहुमानादवैक्षत। प्रीत्या च परमोपेतो राघवः परिवीरः बहुमानेन महता हनुमन्तमवैक्षत। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे चतुष्षष्ठितमः सर्गः।